संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने इकारांत उकारांत शब्दों की जानकारी प्राप्त की है। इस पाठ में हम उनका अभ्यास करेंगे। बाद में हम अन्य शब्दों के विषय में भी जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। सम्भाषणस्य अभ्यासम् इदानीं कुर्मः। पूर्वतनपाठे वयम् उकारान्तपुल्लिङ्गशब्दानाम्, इकारान्तस्त्रीलिङ्गशब्दानाम्, ईकारान्तस्त्रीलिङ्गशब्दानां रूपाणि ज्ञातवन्तः। तेषां विषये इदानीं पुनरपि अभ्यासं कुर्मः। यथा सेतुः, व्यक्तिः, नारी। सेतुः किमन्तः शब्दः? किमन्तः शब्दः? व्यक्तिः किमन्तः शब्दः? नारी किमन्तः शब्दः? उत्तमम्। एतेषाम् उपयोगेन अहं वाक्यानि वदामि। यथा सेतुः दृढः अस्ति, सेतवः दृढाः सन्ति, व्यक्तिः उत्तमा, व्यक्तयः उत्तमाः, नारी पूज्या, नार्यः पूज्याः। इदानीं भवन्तः एकवचनस्य वाक्यं, बहुवचनस्य वाक्यं च वदन्तु। जिज्ञासु ज्ञातुम् इच्छति, जिज्ञासवः ज्ञातुम् इच्छन्ति। उत्तमम्। क्रीडालुः पारितोषिकं प्राप्नोति, क्रीडालवः पारितोषिकं प्राप्नुवन्ति। उत्तमम्। मतिः तीक्ष्णा अस्ति, मतयः तीक्ष्णाः सन्ति। उत्तमम्। सखी विदेशं गच्छति, सख्यः विदेशं गच्छन्ति। सख्यः, पुनः वदतु। सखी विदेशं गच्छति, सख्यः विदेशं गच्छन्ति। उत्तमम्। गृहिणी पाकं करोति, गृहिण्यः पाकं कुर्वन्ति। गृहिण्यः, गृहिणी, गृहिण्यः, गृहिण्यः। साधुः ध्यानं करोति, साधवः ध्यानं कुर्वन्ति। उत्तमम्। गुरुः पाठं पाठयति, गुरवः पाठं पाठयन्ति। नदी प्रवहति, नद्यः प्रवहन्ति। उत्तमम्। नीतिः समीचीना अस्ति, नीतयः समीचीनाः सन्ति। उत्तमम्। भगिनी पृच्छति, भगिन्यः पृच्छन्ति। पत्नी पत्नी प्रश्नं पृच्छति, पत्न्यः प्रश्नं पृच्छन्ति। पुनः वदतु। पत्नीः प्रश्नं पत्नी पत्नी प्रश्नं पृच्छति, पत्न्यः प्रश्नं पृच्छन्ति। गतिः उत्तमा अस्ति, गतयः उत्तमाः सन्ति। जननी शिशुं लालयति, जननी शिशुं लालयन्ति। जनन्यः, पुनः वदतु। जननी शिशुं लालयति, जनन्यः शिशुं लालयन्ति। उत्तमम्। पशुः चरति, पशवः चरन्ति। पशुः चरति, पशुः चरति, पशवः चरन्ति। उत्तमम्। कृतिः श्रेष्ठा अस्ति, कृतयः श्रेष्ठाः सन्ति। इदानीं नूतनानां शब्दानां परिचयं प्राप्नुमः। पिता, माता,
भ्राता। दाता। एते सर्वे अपि शब्दाः ऋकारान्त शब्दाः। पिता इत्यस्य मूलं रूपं पितृ, तन्नाम प्रातिपदिकं पितृ इति। एतस्य वर्णविभागं करोमि। पो इ तु ऋ, तथैव माता मातृ। मु आ तु ऋ। भवन्तः वदन्तु पितृशब्दस्य वर्णविभागं वदन्तु। मातृशब्दस्य वदन्तु। भ्रातृ, एकक्षणं, भ्रातृ। दातृ। एतेषां प्रातिपदिकानाम् अन्ते ऋकारः अस्ति, अतः एते शब्दाः ऋकारान्ताः शब्दाः। किमन्ताः शब्दाः? ऋकारान्तशब्दानां बहुवचनरूपाणि कथं भवन्ति जानीमः। यथा पिता पितरः, माता मातरः, भ्राता भ्रातरः। एकवारं वदन्तु। पिता पितरः, माता मातरः, भ्राता भ्रातरः। समीचीनम्। इदानीम् एतेषाम् उपयोगेन वयं कानिचन वाक्यानि वदामः। यथा पितरः नीतिं बोधयन्ति, मातरः शिशुं लालयन्ति, भ्रातरः कार्यं कुर्वन्ति। इदानीं भवन्तः वाक्यानि वदन्तु। मातरः धनम् इच्छन्ति। उत्तमम्। पितरः कार्यालयं गच्छन्ति। उत्तमम्। मातरः कार्यं कुर्वन्ति। मातरः सेवां कुर्वन्ति। मातरः सेवां कुर्वन्ति। मातरः सेवां कुर्वन्ति। भ्रातरः धनम् इच्छन्ति। भ्रातरः क्रीडन्ति। उत्तमम्। उच्चैः वदतु। भ्रातरः क्रीडन्ति। पितरः धनं सम्पादयन्ति। भवती वदतु। मातरः प्रश्नं पृच्छन्ति। भ्रातरः पाठं पाठयन्ति। पितरः कथयन्ति। मातरः पाकं कुर्वन्ति। भ्रातरः प्रश्नं पृच्छन्ति। मातरः दानं यच्छन्ति। उत्तमम्। भ्रातरः वस्त्रं यच्छन्ति। उत्तमम्। मातरः अलङ्कारं कुर्वन्ति। भ्रातरः आभरणं क्रीणन्ति। उत्तमम्। कन्यापितरः कष्टम् अनुभवन्ति।
न न कन्या इदानीं कन्यापितरः कष्टं न अनुभवन्ति। सत्यं सत्यं इदानीं कन्यापितरः कष्टं न अनुभवन्ति। माता पिता भ्राता आदि रुकारांत शब्द हैं। इनका बहुवचन रूप मातरः पितरः भ्रातरः इस प्रकार से होता है। माता पिता भ्राता बहुवचन रूप मातरः पितरः भ्रातरः। केषाञ्चित् रुकारान्त पुल्लिंग शब्दानां रूपाणि किञ्चित् भिन्नानि भवन्ति, यथा कर्ता कर्तारः, द्रष्टा द्रष्टारः, वक्ता वक्तारः। इदानीं केषाञ्चित् शब्दानां रूपाणि जानीमः। अत्र रुकारांत पुल्लिंग शब्दाः सन्ति। अहम् एकवचनं वदामि, भवन्तः बहुवचनं वदन्तु। कर्ता द्रष्टा होता गन्ता प्रस्ता पठिता श्रोता वक्ता दाता दातारः वदन्तु। रक्षिता नेता हर्ता। कर्ता वक्ता प्रष्टा आदि रुकारांत शब्द हैं। इनका बहुवचन रूप में थोड़ा सा परिवर्तन होता है, जैसे कर्तारः वक्तारः प्रष्टारः। कर्ता वक्ता प्रष्टा बहुवचन रूप कर्तारः वक्तारः प्रष्टारः। इदानीं भवन्तः रुकारांत पुल्लिंग शब्दानां एकवचनस्य वाक्यं तथा बहुवचनस्य वाक्यं च वदन्तु। भवान् आरम्भं करोतु। पठिता पाठं पठति, पठितारः पाठं पठन्ति। उत्तमं। दाता किं यच्छति, दातारः किं यच्छन्ति। श्रोता गीतं शृणोति, श्रोतारः गीतं शृण्वन्ति। द्रष्टा पाठं पठति, द्रष्टारः पाठं पठन्ति। उत्तमं। वक्तारः भाषणं वक्ता वक्ता भाषणं करोति, वक्तारः भाषणं कुर्वन्ति। उत्तमं। होता यज्ञं करोति, होतारः यज्ञं कुर्वन्ति। यज्ञं कुर्वन्ति, पुनः वदतु। होता यज्ञं करोति, होतारः यज्ञं कुर्वन्ति। उत्तमं। दाता कः, दातारः के। उत्तमम्। हर्ता धनं हरति, हर्तारः धनं हरन्ति। रक्षिता रक्षति, रक्षितारः रक्षन्ति। दाता दुर्लभः, दातारः दुर्लभाः। प्रष्टा जनः अस्ति, प्रष्टारः जनाः सन्ति। कर्ता कार्यं करोति, कर्तारः कार्यं कुर्वन्ति। क्रेता पुस्तकं क्रीणाति, क्रेतारः पुस्तकं क्रीणन्ति। योद्धा युद्धं करोति, योद्धारः युद्धं कुर्वन्ति। गन्ता कुत्र गच्छति, गन्तारः कुत्र गच्छन्ति। नेता भाषणं करोति, नेतारः भाषणं कुर्वन्ति। उत्तमम्। एतेषां शब्दानां द्विवचनरूपाणि एवं भवन्ति, यथा पिता पितरौ, माता मातरौ, भ्राता भ्रातरौ,
किन्तु एतेषां रूपाणि किञ्चित् भिन्नानि भवन्ति। कर्ता कर्तारौ, द्रष्टा द्रष्टारौ, वक्ता वक्तारौ, दाता दातारौ एवं रूपाणि भवन्ति। इदानीं भवन्तः प्रथमा विभक्तौ एकवचन द्विवचन बहुवचन रूपाणि वदन्तु। वक्ता वक्तारौ वक्तारः। उत्तमम्। भ्राता भ्रातरौ भ्रातरः। श्रोता श्रोतारौ श्रोतारः। होता होतारौ होतारः। दात्रा दातारौ दाता दाता दातारौ दातारः। उत्तमम्। पठिता पठितारौ पठितारः। कर्ता कर्तारौ कर्तारः। प्रष्टा प्रष्टारौ प्रष्टारः। उत्तमम्। क्षारं जलं वारिमुचक्तुदन्ते तदेव कृत्वा मधुरं वमन्ति संतस्तता दुर्जन दुर्वचांसि ते त्वाचा सूक्तानि समुद्गिरन्ति क्षारं जलं वारिनुचक्बन्ति तदेव कृत्वा मधुरं वमन्ति संतस्तता दुर्जन दुर्वचांसि ते त्वाचा सूक्तानि समुद्गिरन्ति सूक्तानि समुद्गिरन्ति। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। अस्मिन् सुभाषिते सज्जनानां स्वभावः वर्णितः अस्ति। समुद्रस्य जलं लवणम् अस्ति, तत् पातुं कष्टं भवति, तथापि मेघाः तत् जलं पिबन्ति। परन्तु जनेभ्यः वृष्टिरूपेण मधुरं जलमेव वितरन्ति। एवमेव सत्पुरुषाः दुर्जनानां दुर्वचनानि श्रुत्वा अपि दुर्वचनानि न वदन्ति एव, प्रत्युत मधुराणि वचनानि एव वदन्ति। तेषां मुखात् सर्वदा सर्वेषाम् आनन्ददायकानि वचनानि एव निस्सरन्ति। एतदेव सज्जनानां वैशिष्ट्यम्। सुभाषित का अर्थ यह है कि बादल समुद्र का जल पीते हैं। समुद्र का जल तो नमकीन होता है, फिर वे बादल ही लोगों को मधुर जल वर्षा के रूप में प्रदान करते हैं। इसी तरह सज्जन लोग दुष्टों का कुवचन सुनकर भी उनके साथ मधुर वचन से ही व्यवहार करते हैं। अहमिदानीम् एकां कथां वदामि, सावधानं शृण्वन्तु। देवर्षिः नारदः लोकसञ्चारसमये श्रीकृष्णस्य दर्शनार्थं द्वारकां प्रति गतवान्। श्रीकृष्णः तं दृष्ट्वा अर्घ्यपाद्यादिभिः तस्य यथोचितं सत्कारं कृतवान्। अन्ते कुशलप्रश्नोत्तरम् अभवत्। सः नारदः स्वीयम् एकं संशयं श्रीकृष्णं पृष्टवान्। भगवन् भवतः अष्टोत्तरषोडशसहस्रं पत्न्यः सन्ति, तासु भवती का अधिकं स्निह्यति? अथवा सर्वाः अपि समानरूपेण स्निह्यन्ति वा इति। नारदस्य वचनं श्रुतवतः श्रीकृष्णस्य हासः आगतः। सः शिरश्चालनेन
तस्य अभिप्रायं अंगीकृतवान्। श्रीकृष्णः पुनः उक्तवान्, भोः भवतः संशयः उचितः एव, किन्तु परीक्षानन्तरमेव भवतः संशयस्य उत्तरं दातुं शक्नोमि, अतः एवं करोतु, मम पत्नीनां समीपं गत्वा भवान् वदतु यत् श्रीकृष्णः शिरोवेदनया पीडितः अस्ति इति। तत् श्रुत्वा नारदः विस्मितः अपृच्छत्, भोः भवतः शिरोवेदना अस्ति इति मया असत्यं वक्तव्यं वा? तेन किं सिद्ध्यति इति। तदा श्रीकृष्णः वदति, भवतः संशयनिवारणार्थम् एषा काचित् परीक्षा, भवान् तु तत्र गत्वा तथैव वदतु, न केवलं तावत् अपि तु तस्याः दूरीकरणाय प्रियायाः अश्रुजलमिश्रिता पादेन मर्दिता च मृत्तिका यदि मम ललाटे लेप्यते तर्हि एव सा शाम्यति इति च वक्तव्यम्। नारदः श्रीकृष्णस्य उपायं ज्ञातवान्, शीघ्रातिशीघ्रं रुक्मिण्याः अन्तःपुरं गतवान्। श्रीकृष्णस्य शिरोवेदनायाः विषयं तां सूचितवान्। तच्छ्रुत्वा रुक्मिणी अत्यन्तदुःखिता अभवत्। व्यग्रतया सा पृष्टवती, तदर्थं किमपि औषधं कृतं वा इति। औषधनिमित्तमेव अहम् आगतः, भगवतः प्रियायाः अश्रूणि योजयित्वा पादेन मिश्रीकृता मृत्तिका तस्य ललाटे लेपनीया, तदा एव सा शाम्यति इति नारदः उक्तवान्। तत् श्रुत्वा रुक्मिणी उक्तवती, हे महर्षे, किमर्थं माम् अपराधं कर्तुं प्रेरयति भवान्? भगवतः ललाटे मम पादेन मिश्रीकृता मृत्तिका लेपनीया वा? तेन यत् पापं भवति तत् स्वीकर्तुम् अहं सज्जा नास्मि इति। नारदः ततः सत्यभामायाः गृहं गतवान्, तत्रापि एतां वार्तां सूचितवान्, किन्तु सत्यभामा अपि तत् पापकार्यं कर्तुं सापि सज्जा न अभवत्। एवं नारदः एकैकस्याः पत्न्याः समीपम् अपि गतवान्, श्रीकृष्णस्य शिरोवेदनां तत्परिहारोपायं च एकैकामपि सूचितवान्। तासु का अपि पापकार्यं कर्तुं सज्जा न अभवत्। ततः नारदः यदा सर्वाः पत्न्यः न अङ्गीकृतवत्यः तदा सः वृन्दावनं गतवान्। तत्र राधा श्रीकृष्णस्य सङ्कीर्तनं कुर्वती नृत्यन्ती आसीत्। तां दृष्ट्वा श्रीकृष्णस्य शिरोवेदनां तत्परिहारोपायं च सूचितवान् नारदः। नारदस्य वचनं श्रुत्वा राधायाः अत्यन्तं दुःखं जातं, तस्याः नेत्राभ्याम् अश्रूणि निर्गतानि, तानि भूमौ पतित्वा भूमिः आर्द्रा अभवत्। तदा नारदः, यत्र इदानीं भूमिः आर्द्रा अस्ति तत्रत्यां मृत्तिकां भवत्याः पादेन मर्दयित्वा ददातु, तेन श्रीकृष्णस्य शिरोवेदना अपगच्छति इति। तदा राधा अनुक्षणम् अन्यां कामपि चिन्ताम् अकृत्वा पादेन मर्दयित्वा तां मृत्तिकां दत्तवती। तदा नारदः, परन्तु राधे, भवत्याः पादेन मर्दितां मृत्तिकां भगवतः ललाटे लेपयतु इति तु अपराधाय भवेत् खलु, तस्य पापफलं भवत्या अनुभोक्तव्यं भवेत्, भवती विस्मृतवती वा इति पृष्टवान्। तदा राधा उक्तवती, भगवतः निमित्तं यादृशमपि पापफलम् अनुभवामि, नरकं वा गच्छामि इति।
ततः नारदः द्वारकां गत्वा प्रवृत्तं सर्वं श्रीकृष्णं निवेदितवान्। तदा श्रीकृष्णः पृष्टवान्, भवतः प्रश्नस्य उत्तरं ज्ञातं वा इति। तदा नारदः उक्तवान्, यत्र निस्वार्थतया आत्मसमर्पणं भवति तत्र स्नेहः भक्तिः प्रीतिः च भवति इति, अनेन एव ज्ञातम् इति। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः, नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।